नमस्काराः बन्धवः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते आदादिप्रकरणपाठे भवतां स्वागतम् अस्ति। अद्य षड्विंशत्यधिकद्विशततमः पाठः प्रारभ्यते। विगते पाठे दुहप्रपूरणे इति धातोः लट्लकारम् आरभ्य लोट्लकारपर्यन्तं धातुरूपाणि यथास्थानं साधयित्वा निगदितानि। अद्य लङ्लकारम् आरभ्य शेषेषु लकारेषु दुहधातोः रूपाणि उच्यन्ते, यथावश्यकतं साध्यन्ते च। तत्र प्रथमं लङिलकारे परस्मैपदे एकं रूपं साधयित्वा प्रदर्शनीयं। दुहधातोः लङि अडागमे लङः स्थाने परस्मैपदे प्रथम पुरुषैकवचने तिपि अदुहति। कर्तरि शप् इति शपि आदिप्रभृतिभ्यः शपः इति शपो लुकि। तिपि परे धातोः उपधायाः उकारस्य तुगन्तलघुपधस्य च इति गुणे ओकारे अदोहति इति रूपं जातम्। ते इकारस्य इतश्च इति लोपे अदोहत। अदोह इति हलन्तं वर्तते, तस्मात् परस्य तेः अप्रिक्तस्य तकारस्य हल्ङ्याभ्यो दीर्घात् सूतिस्य प्रिक्तं हल् इति सूत्रेण लोपो जायते। लोपे कृते किं रूपं जातम्? अदोह। हकारस्य होढः इति प्राप्तं ढत्वं बाधित्वा दादेर्धातोर्घः इति घत्वं भवति। अदोघ इति रूपं जातं। घकारस्य झलां जशोन्ते इति पदान्ते जस्त्वं गकारः। गकारस्य वावसाने इति चर्त्वं ककारः विकल्पेन भवति। अत्र घकारानन्तरं पूर्वं भषभावो विधेयः। एकाचो बशो भष झषन्तस्य स्थोः पदान्ते। अदोघ इत्यत्र पदं बस वर्तते, अदोघ इति पदान्ते वर्तते। घकारः पदान्ते झषन्तस्य अदोघ इत्यस्य किं भवति? अदोघ इत्यस्य एकाच झषन्तः वर्तते दोघ, तस्य बश् दकारः, तस्य दकारस्य स्थाने एकाचो बशो भष झषन्तस्य द्वोः से द्वे पदान्ते च। अत्र पदान्तत्वं वर्तते। पदान्ते दकारस्य भषभावो धकारः धोघ इति भवति। अधोघ। गकारस्य जस्त्वे गकारे अधोघ, गकारस्य चर्त्वे ककारे अधोक् इति रूपम्। चर्त्वाभावे अधोघ इत्यपि अधोक् अधोघ इति रूपद्वयम्। एवमेव मध्यम पुरुषैकवचने सीपि अपि सेः इकारलोपे सकारस्य अप्रिक्तलोपे तत्रापि हकारस्य घत्वे भषभावे अधोघ इति जायते, जस्त्वे चर्त्वे अधोक् अधोघ इति रूपद्वयम्। प्रथम पुरुषैकवचने मध्यम पुरुषैकवचने च उभयत्रापि अधोक् अधोघ इति रूपद्वयं जायते। द्विवचने तसः तामादेशे तामः ङित्वात् गुणो न भवति। किङिति च इति गुणनिषेधः। तर्हि किं रूपं भवति? अदुह ताम्। हकारस्य घत्वम् अदुघ ताम्। घकारात् परस्य तकारस्य झषस्तथोर्धोधः इति ढकारादेशः। अदुघ धाम्। घकारस्य झलां जश् झषि इति झषि परे जस्त्वं गकारः। किं रूपं भवति? अदुग्धाम्। बहुवचने
लटवत दुहंती इति रूपम साधनीयम, अडाग में अदुहंती, अन्ते इकारस्य इतश्च इति लोपे अदुहंत, तकारस्य संयोगांत लोपे अदुहन इति रूपम। एवं च लङि लकारे परस्मै पदे प्रथम पुरुषे त्रिषु वचनेषु रूपाणि जातानि अधोग अधोग अदुग्धाम अदुहन। मध्यम पुरुषे एक वचने तो रूपम उक्तम एव रूपद्वयम अधोग अधोग, बहुवचने थसः तमादेशे, द्विवचने बहुवचने थस्य तादेशे, अदुहतम अदुहत। अनयोः अपि हकारस्य घत्वं, घकारात् परस्य तकारस्य धत्वं, घकारस्य जस्त्वं गकारः, रूपं भवति द्विवचने अदुग्धम, बहुवचने अदुग्धा। उत्तम पुरुषैक वचने मिपि, मिपः अमादेशे, मिपः पित्वात् तत्र गुणो भवति, धातोः उकारस्य ओकारः, अदोह अम सम्मेलने अदोहम। द्विवचने वस्मसोः सकारस्य नित्यंगितः इति लोपे, प्रत्ययस्य ङित्वात् गुणनिषेधः किङिति च, गुणो न भवति, सम्मेलने अदुहुवा अदुहुमा। एवं च परस्मैपदे सर्वाणि रूपाणि निगदितानि। पुनः सर्वाणि रूपाणि संहत्य वक्तव्यानि। अधोग अधोग अदुग्धाम अदुहन, अधोग अधोग अदुग्धम अदुग्धा, अदोहम अदुहुवा अदुहुमा। इदानीम् आत्मनेपदे, आत्मनेपदे सर्वेपि प्रत्ययाः ङितः सन्ति, सर्वेषु प्रत्ययेषु गुणनिषेधो भवति। प्रथम पुरुषैक वचने त प्रत्ययः अस्ति, अदुह त, प्रक्रिया सैव, हकारस्य घत्वं, घकारात् परस्य तकारस्य धकारादेशः, घकारस्य जस्त्वं, किं रूपम् अदुग्धा। द्विवचने आतां वर्तते, किं रूपं भवति अदुहातां। बहुवचने झः वर्तते, झस्य आत्मनेपदे स्वन्तः इति अदादेशः, रूपं भवति अदुहत। मध्यम पुरुषे थासि अदुह थास, हकारस्य घत्वं, घकारात् परस्य थकारस्य झषस्तथोर्धोधः इति धत्वं, अदुघ धास, घकारस्य जस्त्वं गकारः, अदुग्धास, सकारस्य ऋत्वे विसर्गे अदुग्धाः। द्विवचने अदुहाथां, बहुवचने अधुग्ध्वम्, अत्र द्वे परे भष भावोपि भविष्यति। अदुह ध्वम, हकारस्य घत्वम, अदुघ ध्वम, द्वे परे एकाचो बशो भष इति दकारस्य धकारः, अधुघ ध्वम, घकारस्य जस्त्वम, गकारः, अधुग्ध्वम। उत्तम पुरुषे एक वचने इति अदुहि, द्विवचने वहौ अदुह्वहि, बहुवचने महौ अदुह्महि। एवं च लङि लकारे आत्मनेपदे रूपाणि भवन्ति अदुग्धा अदुहाताम् अदुहता, अदुग्धाः अदुहाथाम् अधुग्ध्वम्, अदुहि अदुह्वहि अदुह्महि। अग्रे विधिलिङि, विधिलिङि कश्चन विशेषो नास्ति, अतः परत्वाभावात् यासुटः या शब्दस्य इ आदेशो अत्र न भवति। विधिलिङि यासुटः सकारस्य लिङः सलोपो नन्त्यस्य इति लोपो भवति, तेहि इकारस्य इतश्च इति लोपो भवति। तशादीनां तामादयः आदेशाः भवन्ति, तेन यासुटः ङित्वात् किं भवति, धातोः उपधायाः गुणनिषेधो भवति। अतः रूपाणि भवन्ति दुह्यात् दुह्यातां दुह्युः दुह्याः दुह्यातं दुह्यात दुह्यां दुह्याव दुह्यामाम्। आत्मनेपदे
सियुट् भवति। सियुटः सकारस्य लिङ्गः सलोपो नन्त्यस्य इति लोपो भवति। तत्र इ अवशिष्यते, तस्य यकारस्य यत्र यत्र वल् परः तत्र तत्र लोपो भवति, अन्यत्र लोपो न भवति। यथा प्रथम पुरुषैकवचने त शब्दे तकारः वल् अस्ति, तस्मिन् परे यकार लोपो भवति, तर्हि रूपं भवति दुः इ त। प्रत्यय संज्ञित्वात् धातोर्गुणो न भवति। सार्वधातुकमपित् इति तादयः प्रत्ययाः ङितः सन्ति, तेन उपधागुणनिषेधो भवति। रूपे संयोगे रूपं भवति दुहीत। आतामि परे यकार लोपो न भवति, यकारः श्रूयते, रूपं भवति दुहीयाताम्। बहुवचने झे झस्य रनादेशे तत्र यकार लोपो भवति दुहीरन्। एवमेव रूपाणि भवन्ति दुहीत, दुहीयातां, दुहीरन्, दुहीथाः, दुहीयाथां, दुहीध्वं, दुहीय, दुहीवहि, दुहीमहि। विधिलिङ्गि उभयोः पदयोः रूपाणि उक्तानि। आशीर्लिङ्गि परस्मैपदे यथा विधिलिङ्गि तद्वत् तत्रापि प्रक्रिया। तत्र यासुटः सकारलोपो न भवति, सार्वधातुकलिङ्गः भवति। सार्वधातुकलिङ्ग अस्ति विधिलिङ्ग, आशीर्लिङ्ग तो आर्धातुकसंज्ञकः वर्तते। लिङ्गाशिषि आशिषि लिङ्गस्तिङ् आर्धातुकसंज्ञः स्यात्। तत्र यासुटः कित्वम् अस्ति, किदाशिषि, कित्वात् गुणनिषेधो भवति। उपधायाः सकारः श्रूयते। प्रथम पुरुषैकवचने न श्रूयते, तत्र सकारस्य संयोगादिलोपो भवति। स त संयोगः अस्ति, संयोगादिः सकारः अस्ति। एवं मध्यम पुरुषैकवचने अपि स इति संयोगः अस्ति। एकः यासुटः सकारः, अपरः सी प्रत्ययावयव सकारः। इकार लोपे कृते तस्य आदेः सकारस्य लोपो भवति। तर्हि रूपाणि भवन्ति दुहियात्, दुहियास्तां, दुहियासुः, दुहियाः, दुहियास्तं, दुहियास्त, दुहियासं, दुहियास्व, दुहियास्मान्। आत्मने पदे सियुटः सकारस्य लोपस्तु न भवति आर्धातुकत्वात्। अतः सी तकारस्य सुडागमोपि भवति। सी स त इत्यस्मिन् परे दुः धातोः, दुः सी स त इति रूपम् अस्ति। धातोः हकारस्य दादेर्धातोर्घ इति घत्वे दुघ् सीस्त, अत्र सकारः परः वर्तते। अतः से परे धातोः झषन्तस्य भष् भावो भवति। एकाचो बशो भष् झषन्तस्य ध्वोः। भष् भावे दकारस्य धकारो भवति। धकारे कृते किं रूपं जातं, धुघ्, धुघ् सीस्त। घकारस्य सकारे परे चर्त्वं, घकारस्य चर्त्वं ककारः। ककारात् परस्य सकारस्य सियुटः सकारस्य षत्वं, कषयोगे षत्वं। सियुटः ईकारात् परस्य सुटः सकारस्यापि आदेशप्रत्यययोः इति षत्वं। तस्य सकारस्य योगे तकारस्य ष्टुत्वं टकारः। तर्हि किं रूपं सिद्धं, धुक्छिष्ट। द्विवचने आतामि, आतामः तकारस्य सुट् भवति। तकारात् पूर्वः आकारात् परः, सुटि कृते आस्ताम् इति प्रत्ययो भवति। स्युडागमस्य सीय इति वर्तते। सम्मेलने आस्ताम् इति प्रत्ययः अस्ति। सीयास्ताम्। दुः धातोः सैव प्रक्रिया। हकारस्य घत्वं, भाषभावः,
दकारस्य धकारः, धकारस्य चर्त्वं ककारः, ककारात् परस्य स्यूटः सकारस्य षत्वं, कषयोः योगे क्षत्वं। किं रूपं जातं? धुक्षीयास्ताम्। एवं च रूपाणि भवन्ति धुक्षीष्ट, धुक्षीयास्तां, धुक्षीरन्, धुक्षीष्ठाः, धुक्षीयास्थां, धुक्षीध्वं, धुक्षीय, धुक्षीवै, धुक्षीमहि। आशीर्लिङ्गि उभयोः पदयोः रूपाणि उक्तानि। अग्रे लुङ् लकार। लुङि लकारे यथा दुष धातु विषये उक्तं, किमुक्तं? छिजादेशं बाधित्वा चिलेः स्थाने कसादेशो भवति। यतोहि अयमपि धातुः दुः धातुः अनिट् वर्तते। दुः धातुः अनिट् वर्तते। अन्तेषु पाठः अस्ति। दुः दिः लिः गुः एते अनुदात्ताः सन्ति, अनिट्काः। अनिट् वर्तते, शलन्तः अस्ति, हकारः शल अस्ति, हकारान्तः शलन्तः अस्ति, एक उपधः अस्ति, उपधायाम् एक उकारः वर्तते। अतः शल इगुपधा धनिटः कसः इति सूत्रेण चिलेः स्थाने सिजादेशं बाधित्वा कसादेशो भवति। तत्र ककारस्य संज्ञायां लोपे स अकारान्तं रूपम् अवशिष्यते। कसस्य कित्वात् धातोः गुणस्य निषेधो भवति। दुः धातोः लुङि परस्मैपदे अडागमे लुङः स्थाने तिवादेशे अदुह ति चिलिलुङि इति चलौ चिलेः स्थाने चिलेः सिच् इति सिजादेशे प्राप्ते तं बाधित्वा शल युग्धा दनितः कसः इति चिलेः स्थाने कसादेशे अदुह स ति इति रूपं जातं। ते इकार लोपे अदुह स त। दुः धातोः हकारस्य घत्वम् अदुघ स त। सकारे परे एकाचो बशो भष् झषन्तस्य ध्वोः इति धातोः बशः दकारस्य भष् भावः धकारः अधुघ स त। घकारस्य चर्त्वं ककारः, ककारात् परस्य सकारस्य षत्वं, कषयोः योगे क्षरूपं। तर्हि किं रूपं सिद्धम्? अधुक्षत। अग्रे अधुक्षताम्, अधुक्षन्, अधुक्षः, अधुक्षतम्, अधुक्षत, अधुक्षम्, अधुक्षाव, अधुक्षाम। परस्मैपदे एतानि रूपाणि। एवमेव आत्मने पदे अपि तत्रापि सैव प्रक्रिया। आत्मने पदे अपि श्लेः कसादेशो भवति। हकारस्य घत्वे सकारे परतः भष् भावः, दकारस्य धकारः, घकारस्य चर्त्वं ककारः, ककारात् परस्य सकारस्य षत्वं, कषयोः योगे क्ष इति रूपम्। आत्मने पदे रूपाणि भवन्ति अधुक्षत। द्विवचने आतामि परे कसस्य अकारस्य लोपो भवति। केन सूत्रेण? कसस्याचि। यदि अकारस्य लोपो न स्यात् तर्हि किं भवेत्? आतो मितः इति आकारस्य इयादेशो भवेत्। अकार लोपे कृते अतः परत्वाभावात् इयादेशो न भवति। अतः रूपाणि भवन्ति अधुक्षत, अधुक्षाताम्, अधुक्षन्त, अधुक्षथाः, अधुक्षाथाम्, अधुक्षध्वम्, अधुक्षि, अधुक्षावहि, अधुक्षामहि। उत्तम पुरुषैक वचने यदि अकार लोपो न स्यात् तर्हि अकारस्य इकारस्य च गुणो भवेत्। अकार लोपे कृते सम्मेलनं भवति। अत्र लुङि लकारे आत्मने पदे कश्चन विशेषोऽपि स्मरणीयः। स कः विशेषः? कः? ग्रन्थे उच्यते
प्रथमं तु अधोक इति लङि लकारे परस्मैपदे एकवचने प्रथम पुरुषैकवचने मध्यम पुरुषैकवचने च रूपम् उक्तम् अग्रे अदोहम परस्मैपदे उत्तम पुरुषैकवचने रूपम् उक्तम् अग्रे अदुग्ध आत्मनेपदे लङि लकारे आत्मनेपदे प्रथम पुरुषैकवचने रूपम् उक्तम् अधुग्ध्वं लङि लकारे मध्यम पुरुष बहुवचने रूपम् उक्तम् अग्रे अधुक्षत लुङि लकारे परस्मैपदे प्रथम पुरुषैकवचने रूपम् अधुक्षत लुङि लकारे आत्मनेपदे प्रथम पुरुषैकवचने रूपम् उक्तम् अन्यानि रूपाणि अस्माभिः निगदितानि। अत्र लुङि लकारे आत्मनेपदे यः विशेषः सोऽपि उच्यते। किं कः विशेषः? लुगुबा दुहेति लुक् पक्षे तथास्ध्वं बहिषु लङ् बदपि। लुङि लकारे आत्मनेपदे दन्त्यादिषु प्रत्ययेषु परतः किं भवति? कसस्य प्रत्ययस्य लुक् भवति। केन सूत्रेण भवति? लुग्बा दुह दिह लिह गुहा मात्मनेपदे दन्त्यागतं सूत्रं गोधातु प्रकरणे। अत्र ये अग्रे धातवः सन्ति दुह धातुम् आरभ्य त्रयः धातवः एतेषु त्रिषु धातेषु इदं सूत्रं प्रवर्तते। लुग्बा दुह दुह अयमेव अस्ति अग्रे अस्ति दिह दिह धातुः अग्रे आगमिष्यति ततः अग्रे वर्तते सूत्रे लिह लिह धातुः अपि अत्रैव दिह धात्वनन्तरम् आगमिष्यति। दुह दिह लिहाम् एतेषां त्रयाणां गो धातुस्तु पूर्वम् आगतः द्वादि प्रकरणे। एतेषां त्रयाणां धातूनां किं भवति? कसस्य लुग् भवति विकल्पेन लुग्वा। केषां? दुह दिह लिह गुहां। कुत्र भवति? आत्मनेपदे लुङि लकारे दन्त्ये अर्थात दन्त्यादौ दन्त्यादौ प्रत्यये परतः। के प्रत्ययाः सन्ति दन्त्यादयः? प्रथमस्तु त प्रत्ययः प्रथम पुरुषैकवचने, द्वितीयः मध्यम पुरुषैकवचने थास् प्रत्ययः, तृतीयः मध्यम पुरुष बहुवचने ध्वं प्रत्ययः, चतुर्थः उत्तम पुरुष द्विवचने वही प्रत्ययः। वकारः अपि दन्त्यः अस्ति वकारस्य दन्तोष्ठम्। एतेषु चतुर्षु प्रत्ययेषु परतः कसस्य लुक् भवति। लुक् नाम प्रत्ययादर्शनम्। प्रत्ययस्य लुक्श्लु लुपः लुक्श्लु लुप् शब्दैः कृतं प्रत्ययादर्शनं क्रमात् तत्तत् संज्ञं भवति। लुक् शब्देन कृतं प्रत्ययादर्शनं लुक् संज्ञं भवति। अतः लुक् शब्देन किं भवति? प्रत्ययस्य अदर्शनं भवति अर्थात् सम्पूर्णस्य प्रत्ययस्य लुग् भवति। लोपः इत्युक्ते अलोन्त्यस्य इति अन्त्यस्य भवति। अलुकि इत्युक्ते सम्पूर्णस्य प्रत्ययस्य लोपो भवति। अत्र लुक् शब्देन सम्पूर्णस्य क्स प्रत्ययस्य लोपो भवति। कुत्र कुत्र? तौ प्रत्यये थासि प्रत्यये ध्वमि प्रत्यये बहि प्रत्यये च। कसस्य लुकि कृते कीदृशं रूपं भविष्यति? यादृशं लङि लकारे आत्मनेपदे भवति। अत्र लङः लुङश्च मध्ये अन्तरं किम्? अयं कस प्रत्ययः एव। लङि लकारे शप् भवति शपो लुक् भवति। अत्रापि लुङि लकारे एतेषु चतुर्षु प्रत्ययेषु कसः भवति कसस्य लुक् भवति। तर्हि धातुः अवशिष्यते अग्रे प्रत्ययाः अवशिष्यन्ते। धातु प्रत्यययोः योगेन रूपं सिद्ध्यति। यथा लङि लकारे प्रथम पुरुषैकवचने किं रूपं भवति? अदुग्धा। तथैव लुङि अपि अदुग्धा। मध्यम पुरुषैकवचने लङि किं रूपं भवति? अदुग्धाः। तथैव अत्रापि लुङि अपि अदुग्धाः इति द्वितीयं रूपं लुक् लुक् पक्षे।
मध्यम पुरुष बहुवचने किं रूपं भवति अधुग्ध्वं तथैव अत्रापि अधुग्ध्वं ध्वमि परे भष्भावो विशेषः किंच उत्तम पुरुष द्विवचने बहौ किं रूपं भवति अदुहुवहि अत्रापि अदुहुवहि लङ्वत् रूपाणि चतुर्षु प्रत्ययेषु द्वितीय विधानि भवन्ति तदेव उक्तं लुग् वा दुः दुहेति लुक् पक्षे तथा सुध्वं बहिषु लङ् वदपि तर्हि एकवारं पुनः लुङि लकारे आत्मनेपदे रूपाणि वक्तव्यानि लुक् पक्षे अपि लुगभाव पक्षे अपि कानि रूपाणि अधुक्षत अदुग्ध अधुक्षथाः अदुग्धाः अग्रे अग्रे अधुक्षध्वम् अधुग्ध्वम् अग्रे अदुहुवहि अधुक्षामहि एतानि अग्रे लृङि लकारे यथा लृटि लकारे स्यौ प्रत्यये परे घत्वानन्तरं धातोः भष्भावो भवति दकारस्य धकारो भवति स्यौ प्रत्यये परे धातोः उपधायाः इकः गुणो भवति तथैव अत्रापि अत्र लृटः अपेक्षया विशेषः कः अडागमः किंच तिवादेः इकारादेः लोपः तशादीनां तामादिः आदेशः अतः लृङि लकारे परस्मैपदे रूपाणि भवन्ति अधोक्ष्यत् अधोक्ष्यताम् अधोक्ष्यन् अधोक्ष्यः अधोक्ष्यतम् अधोक्ष्यथ अधोक्ष्यम् अधोक्ष्याव अधोक्ष्यामाम् आत्मनेपदे अधोक्ष्यत अधोक्ष्येताम् अधोक्ष्यन्त अधोक्ष्यथाः अधोक्ष्येथाम् अधोक्ष्यध्वम् अधोक्ष्ये अधोक्ष्यावहि अधोक्ष्यामहे भवतु अत्रैव पाठविरामः दुः धातोः सर्वाणि रूपाणि जातानि ओम शान्ति शान्ति शान्तिः।